ॐ श्रीगणेशाय नमः। श्रीकृष्णाय नमः। श्रीकृष्णप्रातःस्मरणस्तोत्रम्। ॐ प्रातःस्मरामि युगकेलिरसाभिषिक्तं वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशं युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वं प्रातः स्मरामि दधिघोषविनीतनिद्रं निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभं हृदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपं सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नं गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदीक्षणीयं युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम् प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हं नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम् प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफलास्युः सदा ध्रुवाः। ॐ प्रातस्मरामि युगकेलिरसाभिषिक्तं वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वं प्रातः स्मरामि दधिघोषविनीतनिद्रं निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभं हृदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपं सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नं गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदीक्षणीयं। युग्मश्वरोपमनिजं सुमनोहरं च। लावण्यधाम ललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः। प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ। गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ। प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम्। वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम्। प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां। प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं। सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हम्। नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम्। प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफलाः स्युः सदा ध्रुवाः। ॐ प्रातः स्मरामि युगकेलिरसाभिषिक्तं वृन्दावनं सुरमणीयमुदारवृक्षम्। सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम्। प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम्। उन्निद्रपद्मनयनं नवनीरदाभम् हृदानवद्यललनाञ्चितवामभागम्। प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम्। अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च। प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ। रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ। प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मश्वरोपमनिजं सुमनोहरं च। लावण्यधाम ललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः। प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ। गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ। प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम्। वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम्। प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां। प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं। सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हम्। नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम्। प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः। ॐ प्रातः स्मरामि युगकेलिरसाभिषिक्तम् वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम् प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभं हृदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम् प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हम् नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम् प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः। ॐ प्रातः स्मरामि युगकेलिरसाभिषिक्तम् वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम् प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभं हृदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम्। वत्थाप्यमानमनुपेयमशेषवेशैः। प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ। प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम्। प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हं नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम्। प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः। ॐ प्रातस्मरामि युगकेलिरसाभिषिक्तम् वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम्। प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभम् हृदानवद्यललनाञ्चितवामभागम्। प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च। प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ। प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मश्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः। प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ। प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम्। प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हं नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम्। प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः। ॐ प्रातस्मरामि युगकेलिरसाभिषिक्तम् वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम् प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभं हृदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम् प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हम् नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम् प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफलाः स्युः सदा ध्रुवाः। ॐ प्रातः स्मरामि युगकेलिरसाभिषिक्तम् वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम् प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभं हृदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः प्रातर्ब्रवीमि युगलावपि सोमराजौ। राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ। प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम्। प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हम् नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम्। प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः। ॐ प्रातस्मरामि युगकेलिरसाभिषिक्तम् वृन्दावनं सुरमणीयमुदारवृक्षम् सौरिप्रवाहवृतमात्मगुणप्रकाशम् युग्माङ्घ्रिरेणुकणिकाञ्चितसर्वतत्त्वम्। प्रातः स्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निद्रपद्मनयनं नवनीरदाभम् हृदानवद्यललनाञ्चितवामभागम्। प्रातर्भजामि शयनोत्थितयुग्मरूपम् सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिह्नसखीत्रिगौघम् सख्याव्रतं सुरतकाममनोहरं च। प्रातर्भजे सुरतसारपयोधिचिह्नम् गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषसुबदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ। प्रातर्धरामि हृदयेन हृदीक्षणीयम् युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुपेयमशेषवेशैः। प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरौ स्वजनपालनतत्परेशौ। प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुव्यचरन्तमुदारचिह्नम् लक्ष्म्या उरोजधृतकुङ्कुमरागपुष्टम्। प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीणां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चिन्तनीयमनुमृत्यमभीष्टदोहम् संसारतापशमनं चरणं महार्हम् नन्दात्मजस्य सततं मनसा गिरां च संवेशयामि वपुषा प्रणयेन रम्यम्। प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः।